अत्र सूरा महिष्वासा भीमार्जुन समायुधि युयोधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितान् काशीराजश्च वीर्यवान् गुरुजित् कुन्तिभोजश्च शैव्यश्च नरभुङ्गवः युधामन्युश्च विक्रान्त उत्तमोजाश्च वीर्यवान् सौभद्रो द्रौपदीयाश्च सर्व एव महारथाः अत्र सूरा महिष्वासा भीमार्जुनसमायुधि युयोधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितान् काशीराजश्च वीर्यवान् गुरुजित् कुन्तिभोजश्च शैव्यश्च नरभुङ्गवः युधामन्युश्च विक्रान्त उत्तमोजाश्च वीर्यवान् सौभद्रो द्रौपदीयाश्च सर्व एव महारथाः अत्र सूरा महिष्वासा भीमार्जुनसमायुधि युयोधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितान् काशीराजश्च वीर्यवान् गुरुजित् कुन्तिभोजश्च शैव्यश्च नरभुङ्गवः युधामन्युश्च विक्रान्त उत्तमोजाश्च वीर्यवान् सौभद्रो द्रौपदीयाश्च सर्व एव महारथाः।